कार्तिकेयप्रज्ञाविवर्धनस्तोत्र। ॐ श्रीगणेशाय नमः। श्रीस्कन्द उवाच। योगीश्वरो महासेन कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्र कौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षः फलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत सर्वागमप्रणेता च वाञ्छितार्थः प्रदर्शनः अष्टाविंशतिनामानि मदीयानीति यः पठेत् प्रत्युषं श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यं श्रीमत्कार्तिकेयस्तोत्रं सम्पूर्णम्।